सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम नमस्ते महोदय। धन्यवादः महोदय। नमस्ते भानुमहोदय। नमस्ते। अस्तु, गतकक्षायां वयं रघुवंशस्य द्वितीयसर्गस्य प्रथमश्लोकस्य अन्वयरचनाम् आरब्धवन्तः। तस्य अद्य समापनं कुर्मः। तस्मात् पूर्वं षष्ठी तत्पुरुष स्लैड् मध्ये मया दोषः कृतः। तत्र महती चमूम् एकमेव पदं मया लिखितमस्ति, परन्तु श्लोके महतीं चमूम् अस्ति। यदि समासं कर्तुम् इच्छामः चेत् महाचमूम् इति भवति किल। महत् शब्दस्य त्रिषु लिङ्गेषु महा इति समासे रूपम् आगच्छति। अतः महती चमूः महती चमूः महती चमू इति न भवति। एषः अशुद्धः। अवगतं वा? न महोदय। न, यदि महती चमू अस्ति चेत्, पदद्वयमस्ति चेत्, यदि तस्य वयं समासं कर्तुम् इच्छामः चेत् किं भवति? समस्तपदं किं भवति? महाचमु। महाचमू भवति, नाट् महती चमू। मया गतकक्षायाम् एवं लिखितमस्ति, एषः अशुद्धः। तदेव अहं अस्तु अस्तु। तदनन्तरं श्लोके तु महतीं चमूम् इति अस्ति, महती चमूम् इति न। अस्तु, अत्र अहं पश्यामि, समाधानं न प्राप्तं। यदा प्राप्नोमि तदा दर्शयामि। अस्तु, गतकक्षायां वयं द्वितीयसर्गस्य प्रथमश्लोकस्य अन्वयरचनाम् आरब्धवन्तः रघुवंशस्य। हर्ष महोदय एकवारं पठतु कृपया। आम्। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच। पुनः पठतु अन्तिमं पदम्। धेनुमृषेर्मुमोच। धेनुं ऋषेः मुमोच, धेनुं ऋषेर्मुमोच। धेनुमृषेर्मुमोच। सत्यम्। एतत् पदं पठतु। पीतप्रतिबद्धवत्सां। सत्यम्। एतत् समस्तपदं पठतु। जाया प्रतिग्राहितगन्धमाल्याम्। उत्तमं। सम्पूर्णम् एकवारं पठतु। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां
वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुं मृषेः धेनुं मृषेर्मुमोच। कालिदासस्य एवमेव भवति श्लोकाः। आम्, आम् अस्तु वयं तस्य अभ्यासं करणीयम्। किं महोदय? अभ्यासं करणीयम्। आम् सत्यं तस्य सामान्य अर्थं दृष्टवन्तः। महाराजस् राजदिलीपस्य पत्नी सुदक्षिणा प्रातःकाले नन्दिन्याः गन्धपुष्पैः पूजितवती। नन्दिन्याः वत्सः मातुः क्षीरं पीतवान् अनन्तरं बद्धवान् च। तदनन्तरं दिलीपः धेनुं वनाय मुक्तवान्। एतत् अस्ति सामान्यार्थः एषः। तदनन्तरं पदविच्छेदं कृतवन्तः, सन्धिविच्छेदमपि कृतवन्तः, प्रतिपदार्थानि अपि दृष्टवन्तः। प्रथमपदस्य समस्तपदस्य समास विग्रहवाक्यं वयं दृष्टवन्तः। सर्वैः अवगतं वा एतत्? अत्र प्रश्नाः सन्ति वा? महोदय एकवारं पुनरेकवारं वदतु कृपया। अस्तु अत्र नन्दिनी अस्ति। एतत् पदं नन्दिन्याः विषये अस्ति। नन्दिन्याः किं भवति? गन्धं गन्धः माल्यं द्वयोः उपयुज्य द्वौ उपयुज्य सुदक्षिणा नन्दिन्याः पूजां करोति। अथवा नन्दिन्या गन्धमाल्यां प्रतिग्राहिता। Nandini was made to accept Gandha and Malya. By whom? By Jaya. Jaya is Patni. So, by the Patni who was made to accept Gandha and Malya, her. So, Dvitiya Vibhakyantam asti. So, that Dhenu was taken to the vana for bhojanartham. प्रथमम् अत्र गन्धः माल्यम् इति पदद्वयमस्ति। द्वयोः इतरेतरद्वन्द्वः भवति। गन्धः च माल्यं च गन्धमाल्ये। तदनन्तरं प्रतिग्राहिता इति पदमस्ति। प्रतिग्राहिता केन प्रतिग्राहिता? by whom she was made to accept? पत्न्या सुदक्षिणया अथवा जायया। जायया प्रतिग्राहिते, जाया प्रतिग्राहिते तृतीया तत्पुरुष। अत्र किमर्थं प्रतिग्राहिते अस्ति? प्रतिग्राहितः अथवा प्रतिग्राहितं नास्ति। अनन्तरं गन्धमाल्ये इति द्विवचनपदम् अस्ति। अतः प्रतिग्राहिते, प्रतिग्राहितः, प्रतिग्राहिते, प्रतिग्राहिताः। अतः प्रतिग्राहिते गन्धं जाया प्रतिग्राहिते गन्धमाल्ये ययासा। She who was made to accept by the wife of Dilipa Gandha and Malya, her. So Trutiyartha Samanadhikarana Bahuvrihi. किमर्थम् अत्र प्रतिग्राहिते अस्ति तस्य विषये अवगमनार्थं मया उदाहरणमपि अत्र लिखितमस्ति। हतरावणः इति वयम् इतः पूर्वं दृष्टवन्तः। हतरावणः रामः।
तस्य विग्रहवाक्यं किं भवति? हतः रावणः येन सह तृतीयार्थसमानाधिकरण बहुव्रीहि। एतत् सर्वेभ्यः स्मरणे अस्ति किल? आं महोदय। यदि अत्र रावणः इति एकमेव पदम् अस्ति, एकवचनपदम्। अत्र यदि रावणः अस्ति, कुम्भकर्णः अपि अस्ति, हतरावणकुम्भकर्णः, तस्य विग्रहवाक्यं किं भवति? प्रथमम् इतरेतरद्वन्द्वः रावणकुम्भकर्णः, रावणः च कुम्भकर्णः च। किं So, भवति? रावणकुम्भकर्णो। रावणकुम्भकर्णौ। आम्। तदनन्तरं तदनन्तरं हत रावणः इत्यस्मिन् स्थाने रावणकुम्भकर्णौ भवति। हतः किं भवति? हतौ हतौ रावणकुम्भकर्णौ येन सह। आम्। एतत् अवगतं वा सर्वेभ्यः? न अवगतं चेत् पृच्छन्तु। If you understand this, it's exactly one-to-one mapping to the shloka. अस्तु। इदानीं बाणहत रावणकुम्भकर्णः रामः अस्ति। तस्य किं कर्तव्यं? राजश्री महोदय, भवती प्रयत्नं करोतु। अत्र कस्य विषये प्रसङ्गः अस्ति? बाणहत रावणकुम्भकर्णः। आम् आम् आम्। प्रथमपदे हतरावणः, कस्य प्रसङ्गः अस्ति अत्र? येन रावणः हतः, रामः, रामस्य। रामस्य। द्वितीय उदाहरणे तत्रापि रामः। अत्रापि रामस्य प्रसङ्गः एव। अत्र प्रथमे उदाहरणे, द्वितीय उदाहरणे केवलं रावणकुम्भकर्णयोः हतविषये अस्ति। तृतीय उदाहरणे केन तेषां हतं भवति इति दर्शितमस्ति। अत्रापि रामस्य प्रसङ्गः एव। सो रावण killed Ravana, Hatha Ravana, killed Ravana, he who was killed by Rama, that Ravana who was killed by Rama, that Ravana and Kumbhakarna who were killed by Rama, that Ravana and Kumbhakarna who were killed with an arrow by Rama. Evam. इदानीं वदतु। रावणः च कुम्भकर्णः च रावणकुम्भकर्णौ। प्रथमम् इतरेतरद्वन्द्वः आगच्छति। तदनन्तरं बाणौ हतौ। बाणौ हतौ। बाणहतौ। किमर्थं बाणौ हतौ? एकमेव बाणेन न हन्तुं शक्यते। न बाणैः हतौ। बाणौ न, बाणैः, क्षम्यताम्। एकमेव बाणेन हतौ अपि वक्तुं शक्यते। We know that in a samasa, बाणहता और बाणैः हता और बाणेन हता, they are all बाणाभ्यां हता. The समस्तपदं will be बाणहता only. परन्तु अत्र हतौ किमर्थम्? रावणकुम्भकर्णः अस्ति। रावणकुम्भकर्णः अस्ति। यदि अत्र
रावणकुम्भकर्ण राक्षसाः अस्ति चेत् हताः आ, बाणैः हताः बाणैः हताः। उत्तमम्। सर्वेभ्यः अवगतं वा एतत्? हा, अग्रे किं कर्तव्यम्? बाणैः हतौ बाणहतौ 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 रावणकुम्भकर्णौ। कुम्भकर्णौ येन हाँ, सह those two that were killed, Ravana and Kumbhakarna, by Rama. By whom? By Rama. Banahatau, Ravana Kumbhakarnau, Yena Saha. Same as before, no difference. Or same as the first one. We just kept adding one more pada. Is this Udaharana clear for everybody? आम् महोदय Ah. अत्र रावणकुम्भकर्ण इत्यस्य स्थाने गन्धमाल्य, हत इत्यस्य स्थाने प्रतिग्राहित, बाण इत्यस्य स्थाने जाया अस्ति। दट्स् ऑल। सेम एग्जांपल, वन टू वन मैपिंग। जाया प्रतिग्राहित गंधमाल्यम गंधमाल्या। सो महोदय हाँ, वदतु। अत्र रावणकुम्भकर्ण राक्षसः यत् अस्ति हाँ तत्र बाणाः हताः। हाँ? हाँ, बाणैः हताः, बाणहताः, सत्यम्। परन्तु पर, किं नो why this बाणैः then हाँ why not बाणाः because it is plural हाँ, that बाणैः, is बाणैः तृतीया विभक्ति, बाणेन, बाणाभ्यां, बाणैः, बाणी ओके बहुवचन एव। धन्यवादः हाँ धन्यवादः हाँ। So do you see the similarity between this and Jaya Pratigrahita Gandhamalya? Is this clear? आं महोदय Hmm. हाँ, इदानीं पश्यतु। जाया बाण प्रतिग्राहित हत गन्धमाल्यां रावणकुम्भकर्णः। अत्र माल्याम् अस्ति, तत् द्वितीया विभक्तौ। सो गन्धमाल्या इति स्वीकरोतु। गन्धमाल्या and then we add the tam. Think about this for a second. Is this clear or no? Tell me. अत्र प्रश्नः अस्ति वा? महोदय नमस्ते। वदतु रोहिणी महोदय। सो माल्या इति पदं किं सूचयति? वत्सः अर्धमाल्य। न अवगतं, पुनः कृपया पृच्छतु। माल्या हा माल्या इति पदं हा। किं सूचयति? Does it refer to the mala itself or the vatsa? No, it doesn't refer to Vatsa or Malya. It refers to Nandini. So Nandini is the vatsa, no? No. So Atra Nandini is the Mata. Nandinyaha Vatsaha api asti. So Kamadena is the mother. Kamadenoho prasangah atra nasti. So Dilipa comes to do the seva for Oh, Nandini, and Nandini herself has a Vatsa. अस्तु महोदय, अस्तु। अस्तु, तदनन्तरं पीतप्रतिबद्धवत्साम् इति अनन्तर
समस्तपदमस्ति अत्र किञ्चित् अस्माभिः न पठितम् एतत् पीतप्रतिबद्ध इत्यस्य विग्रहवाक्यम् एवं करणीयम् पूर्वं पीतः पश्चात् प्रतिबद्धः पीतप्रतिबद्धः विशेषण उभयपद कर्मधारयः इति अस्ति so don't worry about the type of samasa try to understand the artha so पीतप्रतिबद्ध इत्यस्य अर्थः अस्ति कोऽपि अस्ति अत्र वत्सः नन्दिन्याः वत्सः अस्ति प्रथमं सः क्षीरं पिबति मातुः क्षीरं पिबति तदनन्तरं तस्य बन्धनं भवति सो पानसमये तस्य बन्धनं न भवति किल अथवा बन्धनानन्तरं सः न पिबति किल अत्र प्रथमं सः पिबति तदनन्तरं तस्य बन्धनं भवति पीतप्रतिबद्धः एषः अर्थः अवगतम् जस्ट फॉर पीतप्रतिबद्ध तदनन्तरं पीतप्रतिबद्धः वत्सः यस्याः सा पीतप्रतिबद्धवत्सा अत्र वत्सामस्ति अतः तामिति योजनीयम् पीतप्रतिबद्धवत्सां षष्ट्यर्थ समानाधिकरण बहुव्रीहिः so for now accept that pitapratibaddha is ekapadam forget about the type of samasa so pitapratibaddha and vatsa परन्तु अत्र प्रसङ्गः वत्सस्य प्रसङ्गः नास्ति बन्धनकार्यस्य प्रसङ्गः अपि नास्ति पानक्रिया तस्यापि प्रसङ्गः नास्ति प्रसङ्गः अन्यस्य विषये अस्ति नन्दिन्याः विषये अस्ति सो दट इज बहुव्रीहि बाय डेफिनिशन एतत् अवगतं वा महोदय अत्र यस्याः सा तां रैट् सत्यम् एवमेव लिखितमस्ति ओ यस्याः ओ क्षम्यताम् अस्तु यशोधनः कोऽपि प्रयत्नं कर्तुम् इच्छति वा कस्य विषये प्रसङ्गः अस्ति कस्य प्रसङ्गः अस्ति अत्र यशोधनः कामधेनु कामधेनु राजा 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 दिलीपस्य विषये अस्ति अर्थः कः सो आर वी टॉकिंग अबाउट यश आर वी टॉकिंग अबाउट धन नो you are talking about Dilipa so what type of samasa bahuvrihi what type of bahuvrihi यस्य धनः यस्य यशः धनः यशः यस्य धनम् अस्ति सः यशोधनः विग्रहवाक्यरूपेण वदतु यशः सत्यं यशः धनं यशः धनं यस्य सः सत्यं यशः धनं यस्य सः समानाधिकरण बहुव्रीहि षष्ट्यर्थे अत्र यशोधनम् इति अपि पदमस्ति दट इज यशः एव धनं दट इज अ कर्मधारय
We will cover it in a later class. This is only given as a reference. So here, Yashaha Dhanam Yasya Saha. So he whose wealth is his fame. Yasho Dhanam Ityatra tu Yashaha Eva Dhanam. So for whom only Yashas is the Dhanam. So he doesn't have any other Dhanam. So प्रायः कोऽपि भिक्षुकः वा कोऽपि पूर्वस्मिन् काले तस्य समीपे धनमस्ति इदानीं धनं नास्ति तस्य धनं यशः एव अवशिष्यते इत्यर्थे यदि वक्तुम् इच्छामः चेत् यशो धनं कर्मधारयः भवति. So forget about this one. यशः धनं यस्य सः यशो धनः. Is everybody clear on these three samasas? Astu. Mahodaya, that Yashaha, is that Sashtyantam? I was hesitating because I thought Yashaha is the Pratama Vibhakti. Na? Yashas Shabdasya Pratamantam Yashaha. Satyam. But you have written Sashtyartha Samanadhikarana. Oh, yes, yes. Okay. Yes, yes. Parantu Mahodaya, you had mentioned in Samanadhikarana Bahuvrihi, only from Dvitiyantam it will start, no? In Samanadhikarana Bahuvrihi, I think you had mentioned that. So, this one, Yam, Yena, Yasmai, Yasmat, Yasya, Yasmin. So, this will start from Dvitiya. This Yad Shabd. Oh, not the Yashadhanam. No. Sorry, I confused. I got Atra eva pashyatu. Hata Ravanaha, Hataha Ravanaha, Yena Saha. What type of samasa? Trutiyartha Bahuvrihi, Samanadhikarana. Atra Hataha Prathama Vibhakti asti, Ravanaha api Prathama Vibhakti asti, kila? So it is the Yad Shabda that starts from Dvitiya to Saptami. Astu. It's a little too many things to remember. I agree. Astu. Tadanantaram Akanksha Kramena Anvayam Kartavyam. Rohini Mahoday Bhavati Prayatnam Karvatu. क्रियापदम मुमोच कः विमोच अधिपः विमोच कीदृशः अधिपः यशोधनः अधिपः किं मुमोच धेनुं मुमोच किं वा तत्र धेनु लिंगम किं तत्र कां मुमोच धेनु मुमोच उत्तमम् धेनु मुमोच कीदृशः धेनुं अत्र धेनुम् इति तस्य लिंगं स्त्रीलिंगम् अस्ति विभक्तिः द्वितीया विभक्तिः अस्ति कीदृशीं धेनुं जाया प्रतिग्राहित गन्धमाल्यां धेनुं पुनः कीदृशीं पीत प्रतिबद्धवत्साम् उत्तमं धेनुं वनाय how do you say
अहम् अग्रे वनाय इत्यस्य विषये वक्ष्यामि, परन्तु चतुर्थी विभक्ति अस्ति विभक्ति चतुर्थी हा, चतुर्थी किमर्थं कस्मै मुमोच कस्मै वन कस्मै इति वन इति नपुंसकलिङ्गं, वनं वने वनानि, कस्मै कस्मै वनाय मोच प्रजानाम् अस्ति प्रजानां अस्ति। केषाम् अधिपः येषाम् अधिपः प्रजानाम् अधिपः। प्रजानाम् अधिपः So when you विषय कः मुमोच अधिपः मुमोच, if you ask केषाम् अधिपः प्रजानाम् अधिपः, meaning will become clear for you. आम् आम् तदनन्तरं ऋषेः अस्ति। What belongs to the Rishi? Vasishthas. Denum. Hmm. Denum. Kasya. षष्ठी विभक्ति। Kasya jenu. Denu. Sudambam. धेनुं मुमोच, कस्य धेनुः ऋषेः धेनुः। ऋषेः मुमोच। कदा मुमोच प्रभाते मुमोच। एवमेव तादृशम् उत्तमम्। कः मुमोच अधिपः अथवा दिलीपः, कासाम् अधिपः, केषां न कासाम्। कासा किमर्थं कासाम् अस्ति? स्त्रीलिङ्गपदम्। प्रजा इति स्त्रीलिङ्गपदम्। उत्तमम्। कीदृशः अधिपः? यशोधनः अधिपः। कां मुमोच? धेनुं मुमोच। कीदृशी धेनुं? जाया प्रतिग्राहितगन्धमाल्यां। पुनः कीदृशीं धेनुं? पीतप्रतिबद्धवत्सां। कस्य धेनुं? ऋषेः धेनुं मुमोच। कस्मै मुमोच? वनाय मुमोच। कदा मुमोच? प्रभाते मुमोच। सुलभमेव किल? अत्र क्रमेण वक्तुं न शक्नुमः। भवती क्रमेण एव उक्तवती किल? अधिपः प्रजानाम् अधिपः, that is taken at the first. That comes from abhyasa. It should be कीदृशीं. कीदृशीम् एव अस्ति. Font, some fonts don't display the chinnam properly, so I have to change the font in that case. कीदृशीं धेनुं. So the only difficulty here are the samasta padas and their vigraha vakya. Once that is done, the akanksha krama is very easy. Idanim anvayam vadatu. अतः प्रजानाम् अधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां यशोधनः अपि यशोधन अधिपः प्रजानाम् अधिपः यशोधनः
प्रभाते जाया प्रतिग्राहितगन्धमाल्यां पीतप्रतिपत्तवत्सां धेनुं ऋषेः धेनुं वनाय मुमोच। उत्तमम् उत्तमम्। अथ यशोधनः प्रजानामधिपः जायाप्रतिग्राहितगन्धमाल्यां पीतप्रतिबद्धवत्सां ऋषेः धेनुं प्रभाते वनाय मुमोच। उत्तमम्। तात्पर्यं वदतु कृपया। तात्पर्यं किञ्चित् कष्टं चिन्तयतु। यदा रोहिणी महोदया चिन्तयति, कोऽपि अन्यः प्रयत्नं कर्तुम् इच्छति वा? राजश्री महोदय प्रयत्नं करोति वा? करोमि महोदय। अथ दिलीपः पत्न्या सुदक्षिणया प्रतिग्राहित स्वीयपदम् उपयोगं करोतु. You don't have to use the whole samasa. You can break it up and do it in your own padas, own words. सुदक्षिणया पत्न्या सुदक्षिणया पूजिता धेनुं गन्धं च माला च गन्धमाल्यां पूजित धेनुं गन्धमाल्याभ्यां पूजितां धेनुं गन्धमाल्याभ्यां पूजितां धेनुं पीतप्रतिबद्धवत्सां धेनुं तस्य पीतप्रतिबद्धवत्साम् इत्युक्ते तस्य धेनोः क्षीरं धेनोः क्षीरं पीतपुत्रः अहमेकं वक्तुम् इच्छामि। भवती एकवाक्यमेव उपयोगं कर्तुं प्रयत्नं करोति. Break it up into many sentences, no? You don't have to do it in one vakya. Astu. It will become easier for you that way. So tell it like a story. नन्दिन्याः पुत्रः क्षीरं पीत्वा बध्यते गन्धं च गन्धमालाभ्यां द्वारा पूजित सुदक्षिणया पूजित नन्दिनी सुदक्षिणया पूजित ऋषेः वसिष्ठ पूजित नन्दिनीं प्रजानाम् अधिपः यशोधनः दिलीपः प्रभाते प्रातःकाले वने मुक्तवान्। उत्तमम् उत्तमम्। मधुमती महोदय, भवती प्रयत्नं करोति, कर्तुम् इच्छति वा?
महोदय। करोतु। हम्म, uh, I had all the sentences in mind when you asked me to say. Now I'm totally blank. Mm. So Sudakshnaya nan Gandhamalyam Gandhamalyena Nandinim Pujitavati Anantaram माल्याभ्यां माल्येन न Malyam Pujitavati Anantaram Dilipaha Nandinyaha पुत्रेण सह वनं गच्छति वने पुत्र वत्सः दिलीपः वनं गच्छति वत्सेन सह वनं गच्छति अत्र पश्यतु प्रतिबद्धः he was tied, the vatsa was tied, so he is not going to Nandini went to the only Nandini went with Dilipa. The baby was tied after he drank milk. इदानीं वाक्यं so वत्सः वत्सेन बद्ध्वा वत्सः बद्धः वत्सेन वत्सः tied somebody. Vatsena is what? By the Vatsa. Okay. वत्सेन पीतः तदनन्तरं सः बद्धः एवं वक्तुं शक्यते. By the Vatsa was drunk and then he was tied. प्रातःकाले दिलीपः यशोधनः दिलीपः वत्सम् वनाय आनयति. वत्सं न धेनुं. So here Vatsam is referring to Nandini. Pita Pratibadha Vatsam. She whose son drank milk and was tied. That Nandini. So here Vatsa is not referring to the son. We saw that this is a Bahuvrihi Samasa. You only said it's a Bahuvrihi, remember? So he whose son drank milk and was tied, that woman or that she, Nandini. Nandini. गाम अपि वक्तुं शक्यते. धेनुम् इत्यस्मिन् स्थाने गाम वने मुक्तवान्. उत्तमः प्रयत्नः. Hard to make up things on the spot. चिंता नास्ति. I'm sorry. नहीं. I'm glad you tried. अस्तु. अत्र मया लिखितं तात्पर्यमस्ति. अत्र एकं विशेषणमस्ति. वनाय मुमोच. किमर्थं वनाय इति अस्ति. अत्र चतुर्थी विभक्ति. वनाय is in चतुर्थी विभक्ति. यदा वयं तुमुन् अर्थे किमपि पदस्य प्रयोगं कर्तुम् इच्छामः चेत्
तस्य चतुर्थी विभक्तिः भवति। अत्र वनाय इत्युक्ते वनं गन्तुम् इत्यर्थः। So to go to the forest, Dileepa released Nandini ityartha. So atra pashyatu dhenum prabhate vanam gantum mumocha. If we rewrite this vanaya as vanam gantum mumocha, then the artha becomes clear. So whenever we have chaturthi vibhakti, sometimes it is a tuman artha. उदाहरणानि पश्यामः, सुलभतया अवगच्छति। सः फलेभ्यः आपणं गच्छति। सो फलेभ्यः, so this is in chaturthi vibhakti bahuvachanam. So try to convert this into a tumun rupam. So vanam gantum became vanaya. Phalebhyaha, for fruits he went to the shop. कः प्रयत्नं कर्तुम् इच्छति? हर्षा महोदय, भवती प्रयत्नं करोति वा? आं महोदय, फलं क्रेतुम् आपणं गच्छति। फलानि क्रेतुं, फलं क्रेतुं, फलौ फले क्रेतुं किमपि उत्तमम्। भिक्षुकः भिक्षायै फलानि आनेतुं शक्यते। Try this, Madhumati Mahoday. फलानि आनेतुं सम्यक् भवति। फलानि आनेतुं न, क्रेतुं, to bring. Anetum means to bring. For he to buy, he went to the अस्तु फलानि आनेतुम् आपणं गच्छति, तदपि वक्तुं शक्यते। एतत् प्रयत्नं करोतु महोदय, मधुमती महोदय। भिक्षुकः भिक्षायै आगतः। भिक्षुकः भिक्षां to get, भिक्षां प्राप्तुं उत्तमं। भिक्षां प्राप्तुं, सत्यं, भिक्षां प्राप्तुम् आगतः, नो चेत् भिक्षां स्वीकर्तुम् आगतः। प्रशांत महोदय, प्रयत्नं करोतु। सा धनाय गृहं विक्रीणीते। सा धनं प्राप्तुं गृहं विक्रीणीते। आम्, सत्यं, धनं प्राप्तुं गृहं विक्रीणीते। राजश्री महोदय। सः विवाहाय प्रस्थितः। सः विवाहं कर्तुं प्रस्थितः। विवाहं कर्तुं प्रस्थितः। एकम् अन्यमपि अर्थमस्ति अत्र। कारयितुं। कारयितुम्, ओके। तृतीयम् अर्थमपि अस्ति। to see, विवाहं द्रष्टुं, सत्यं, द्रष्टुं, कर्तुं, कारयितुं, सत्यं, किमपि। सो नौ वनाय अवगतं वा? किमर्थम् अत्र वनाय अस्ति इति? अस्तु। अस्तु, we saw this one. So that was for the last week's slide. अद्य अन्तिमः सामान्य तत्पुरुषः
तत्पुरुषस्य प्रभेदः अवशिष्यते चतुर्थी तत्पुरुषः तत् पश्यामः। मधुमती महोदय पठतु कृपया। I'm sorry. चतुर्थी विभक्त्यन्तं तदर्थ अर्थ बलि हित सुख रक्षित शब्दैः समस्यते। अर्थः कः? तदर्थ अर्थ बलि हित सुख रक्षित शब्दानां और शब्दैः चतुर्थी विभक्ति प्रयुज्यते। अत्र पूर्वपदं किं भवति? प्रथमा विभक्त्यां सुबन्तं भवति। प्रथम विभक्त्यां भवति। सामान्य तत्पुरुष तस्य नियमः कः? तृतीया तत्पुरुष बाणेन सह बाणः कः? प्रथम पूर्वपदं चतुर्थी विभक्त्याम् अस्ति। Always in सामान्य तत्पुरुष पूर्वपद is in द्वितीया तृतीया चतुर्थी पंचमी षष्ठी और सप्तमी। उत्तरपदं षष्ट्यन्तं भवति। षष्ट्यन्तं वा? 1 and 6 no? Oh, that was good. तत्तु प्रथमा तत्पुरुष। कोऽपि स्मरति वा? उत्तरपदस्य प्रथम। So from Ditya to Saptami Tatpurusha, the Purvapada Vibhakti changes according to the type of Tatpurusha, but the Uttarapada will always be in Prathama Vibhakti. So Chaturthi Tatpurushe Uttarapade Tadartha, Artha, Bali, Hita, Sukha, Rakshita, only these padas can be in can be Uttarapada. No other pada can be in Uttarapada. Pathatu Madhumati Mahoday. चतुर्थ्यन्तं सुबन्तं पूर्वपदम् अर्थ बलि हित सुख रक्षित उत्तरपदं प्रथमा विभक्त्याम् भूतेभ्यः बलिः बलिः। अर्थः कः अत्र? न जानामि। कोऽपि जानाति? भूत इत्युक्ते अत्र किं? पिण्डबलि। न अवगतं। पिण्डबलि भूतबलि भूतानां। क्षम्यतां, न सम्यक् श्रूयते। Your audio is not very clear, Mahodaya. भूतानां न भूता बलिना भूतेभ्यः elements सत्यं। भूता मीन्स एलिमेंट्स। बलि अत्र बलि इत्युक्ते अन्नप्रदानम्। उत्तमम्। अन्न केवलम् अन्नं न, किमपि प्रदानम्, ऑफरिंग। उत्तमम्। भूतेभ्यः बलिः, बलिः भूतबलिः किम् ओदनः इति बलिरूपेण दीयते। सो भूतबलिः ऑफरिंग टू द एलिमेंट्स इत्यर्थः। उत्तमम्। मरणानन्तरं दशमदिने
भूतबलिः दीयते। सत्यं। रोहिणी महोदय। गवे हितं कार्यं। पूर्वपदस्य गवे हितं प्रातिपदिकं किम्? गो दो। समस्तपदं किम्? गवे गोहितं गोहितम् उत्तमं। गोहितं फार् द बेनिफिट् आफ् द कौ किमपि कार्यं गोहितं। रामु महोदय प्रयत्नं करोतु। स्वजनेभ्यः सुखम्। प्रातिपदिकं फार् स्वजनेभ्यः स्वजनः स्वजन। स्वजन सम्पूर्णपदं किं भवति? स्वजनसुखम्। स्वजनसुखम् उत्तमम्। प्रशांत महोदय। महोदय शिश्वे रक्षितं शिशु रक्षितं। सत्यं शिशुरक्षितं मधुरम. So for the child something was saved, maybe a sweet. So the sweet was saved for the child. So shishurakshitam madhuram, the sweet that was saved for the child. Ityartha. The karyam that was done for the benefit of the cow. The rice that was given as offering to the elements eva. So पूर्वपदं चतुर्थी विभक्त्यां भवति, उत्तरपदं प्रथमा विभक्त्यां भवति. उत्तरपदे अर्थ बलि हित सुख रक्षिता एतानि पदानि एव भवितुम् अर्हन्ति, अन्यानि पदानि न. अत्र बलि अस्ति, हित अस्ति, सुख अस्ति, रक्षिता अस्ति. अर्थविषये अग्रे वक्ष्यामि, किञ्चित् अधिकं वक्तव्यम् अत्र. So let's focus on these four for now and do the abhyasa. Mhoday, Odinaha, like the first one, which na Bhutabali. Bhuta is all the elements, 5 elements of nature. For them, offering, Bali is offering. Oh, yeah, this Artha we came across in Dvitiya, Ekadesha. That Pratham. is Ardha. Ardha, half. Oh, that's Ardha. This is Artha. Prashant Mahodaya, this is clear? Something that which is offered to the elements as a offering. The word Odinaha, like I forgot its meaning. Which one? Odinaha. Oh, rice. Rice. Dhanyavad. Rajashri Mahodaya. सर्वेभ्यः सुखं. समस्तपदं सर्वसुखं. सर्वसुखं. मधुमती महोदय. कुशलाय रक्षितं. Sorry, कुलाय रक्षितं. कुलरक्षितं. कुलरक्षितं धनम् अवगतं वा? अर्थः कः? Money that has been or dhanam. Kulaya Sajjikritva for the family. Money that is saved for the family. उत्तमम्. हर्ष महोदय.
राष्ट्राय बलिः प्राणः राष्ट्रबलिः राष्ट्रबलिः अर्थः कः अत्र? for the sake of nation. The life Pran is in life offer. is devoted like a sainika. उत्तमम्. Selfless service. स्वातंत्र्य सेनानी. रोहिणी महोदय. महिलाभ्यः हितं महिलाहितं महिलाहितम्. इदानीं विग्रहवाक्यं वक्तव्यं. राजश्री महोदय. आत्मने हितम्. उत्तमम्. आत्मने हितं. पूर्वपदं has to be in चतुर्थी विभक्ति. सो आत्मने हितम्. आत्मन् इति प्रातिपदिकं. तस्य चतुर्थी एकवचनरूपम् अस्ति आत्मने. प्रशांत महोदय. Is it रोगिण्य? रोगिन् इति प्रातिपदिकम् अस्ति. रोगिण्य हितं रोगिण्ये रोगिणे सत्यं. रोगिणे हितं रोगी हितं. हर्ष महोदय. सुरुद्रक्षितं. पुनः सुरुद्रक्षितं. सुहृद्रक्षितं. सुहृद्रक्षितं. पूर्वपदस्य प्रातिपदिकं किम्? सुहृत्. सुहृत् अस्ति. चतुर्थी विभक्तिरूपं सुरत भवता भवता भवते सुहृते. सुहृते रक्षितं. सुहृदे सुहृते रक्षितं. द्विवचनं वक्तुम् इच्छामः चेत् द्विवचन सुहृद्भ्यां. बहुवचने बहुवचने सुहृद्रेभ्यः. सुहृदेभ्यः रक्षितं. क्षम्यतां. सुहृद्भ्यः. सुहृदे सुहृदाभ्यां सुहृद्भ्यः रक्षितम्. उत्तमम्. मधुमती महोदय. देवबलिः देवाय बलिः. द्विवचने देवाभ्यां बलिः. बहुवचने देवेभ्यः बलिः. उत्तमम्. देवेभ्यः बलिः. So we covered Bali, Hita, Sukha and Rakshita. Now let's go to Artha, because Artha has a kinchit deeper Rajashri Mahodaya, Bhavati Patthatu Krupaya. किम् अस्ति मधुमती महोदय? I had a doubt. So when the Samasta Padam is given, from there when we write the Vigraha Vakyam, how would we know it is Chaturthi or not Chaturthi Tatpurusha? For example, if you say not this Rashtra, there was Rashtra Hitam. You have Rashtrapatihi. How would you, if that is the Samasta? So that is the whole point of this rule. So if the Uttarapada happens to be Artha, Bali, Hita, Sukha, Rakshita, then it will be Chaturthi Tatpurusha. If it is Rashtra. So Rashtra Rahita can be
Rashtra plus Rahita. Rakshita. Sorry, Rakshita. Rashtra plus Rakshita. Ah. So how Ra- would we know it is? I mean, in a different context, because we're studying in Chaturthi, we're able to relate it. Otherwise, how would So look at Rashtra Rakshita is there. So what is the Uttara Padam there? Rakshita? Rakshita. So if Rakshita comes, it will be Chaturthi Tatpurusha only. It cannot be any other Tatpurusha. So that is the whole point of studying these rules one by one. So if Ardha comes, it will be Prathama Tatpurusha. If it is Prapta or Shrita, it will be Dvitiya Tatpurusha, like that. So that is why we have to remember what are the possible choices in the Uttarapada. So these, for example, Bali will not come in any other Samanya Tatpurusha. It will come only in Chaturthi Tatpurusha. So that is how to know. Should it be a samasa at all? Is what I'm saying. I mean, how would, can it be a word with? Then you have to know the meaning based on the context. Everything is dependent on context. Without context, we cannot say whether it is a sandhi or samasa or just two padas sitting next to each other. It all depends on the context. राजश्री महोदय कृपया पठतु. चतुर्थी तत्पुरुषः अर्थशब्देन चतुर्थ्यन्तं नित्यं समस्यते. अर्थः कः? यदि अर्थ इति शब्दः अस्ति चेत् समासः नित्यं भवति. यदि उत्तरपदे अर्थ शब्द अस्ति चेत् तत् सर्वदा चतुर्थी समासं भवति, चतुर्थ्यन्तं समासं भवति. पूर्वपदं वदतु. चतुर्थ्यन्तं सुबन्तं पूर्वपदम् अधिकम् अर्थशब्दम्. अर्थ विल बी उत्तरपदम्. विग्रहवाक्ये अर्थशब्दं न भवति. पठतु एकम् उदाहरणम्. पुत्राय अयम् पुत्रार्थः. अत्र अयम् इत्युक्ते किं? पुत्राय अयम्. अयम् इत्युक्ते इदं शब्दस्य पुल्लिङ्ग एकवचनरूपम्. आङ्ग्लभाषया तस्य अर्थः कः? this person. Putraya, for the son, this. What is this? For example, Ashvaha. So, if you encounter a pada, samasta pada called Putrartha, its Vigraha Vakyam will be Putraya Ayam. So, Tatra Artha, which is the Uttara Padam, will not be seen in the Vigraha Vakyam. In its place, there will be Idam Shabda, appropriate form of Idam Shabda. How do we determine what the appropriate form of Idam Shabda? I will explain in a second. Let's look at other examples. So, Putrarthaha Ashvaha ityukte kim? Putrarthaha forget Vigraha Vakyam. Putrarthaha Ashvaha asti iti Vakyam asti chet kim bhavati? Tatra artha kaha? For the Ashwa that is there for the Putra. Right?
Sambhashanartha bhasha. What does the meaning of this? Forget the Vigraha Vakya. Sambhashanartha bhasha. The language which is there for Sambhashanam. Language for conversation, Sambhashana. Chatrartham pustakam. The book which is there for the student. Book for the student. So, atra artha ityukte for somebody. And for is, of course, Chaturthi Vibhakti. So, Ashwa that is there for the Putra, Bhasha that is there for Sambhashana, Pustakam that is there for the Chhatra. So, Putrartha, Sambhashanartha, Chhatrartham. Now, if you look at the Vigraha Vakya, Putrartha Ashvaha asti. Putrartha ityasya Vigraha Vakyam Putraya ayam. So, in the Vigraha Vakya, the Artha Shabda is not seen. In its place, ayam drishyate. Atra Dvitiye Udaharane Sambhashanaya Artha is not seen. In its place, iyam is seen. What is iyam? Srilingam. Idam Yes, she. Srilinga Prathama Vibhakti Ekavachana. Chhatrartham Chhatraya Artham na idam asti. Idam means Napunsakalinga. Napunsakalinga. So, Strilinga, Pullinga, Strilinga, Napumsakalinga is determined by this some other pada which we are using. So, whenever you encounter a pada that has a artha ending, it is a viseshanam to something else. So, the Chaturthi Tatpurusha Samasa that ends in artha will be a viseshanam to something else. So, Putrartha Ashvaha. Bhasha Strilinga Padam Asti, Sambhashanartha Bhasha. Pustakam Napumsakalingam Asti, Ataha Chhatrartham Pustakam. So, depending on whether we are referring to a Napumsakalinga, Strilinga or Pullinga Pada, appropriate form of the Idam Shabda should be used. So, Putraya ayam ashvaha or Putraya eshaha ashvaha, if it is easier to remember. So, eshaha is the same as ayam, right? So, Putraya eshaha ashvaha, Putrarthaha ashvaha, Sambhashanaya esha bhasha, Sambhashanartha bhasha, Chhatraya etat pustakam Chhatrartham pustakam. So if ayam, yam and idam are confusing, use the eshaha, esha or etat for avagamanam. But for the convention is to use the idam shabda. Udaharanani pashyamaha, then it will become more clear. Etadapi pathatu mahoday. साधारणतया एषः समासः विशेषणं भवति. अतः समस्तपदस्य लिङ्गं वचनं विभक्तिः च विशेष्यम् अनुसरति. So that is a standard rule. If it is a Viseshanam, then its Linga, Vachana, Vibhakti will be dependent on the Viseshyam. Devaya ayam, Devartah dhupah. So Devaya eshaha dhupaha or Devaya ayam dhupaha. So Devaya ayam becomes Devarthaha dhupaha. What is the meaning of this? The dhupaha
for the Devah. Dhupa, that is there for the Deva. So Vigraha Vakyam will be Devaya Ayam. Devaya Iyam Devartha Puja. अर्थः कः? एषा पूजा देवाय देवाय अस्ति. The puja that is for the Deva. So Devaya Yesha Puja अथवा Devaya Yam Puja Devartha Puja. नपुंसकलिङ्गम्. देवाय इदं देवार्थं नैवेद्यम्. So Devaya एतत् नैवेद्यं, नो चेत् Devaya idam naivedyam becomes Devartham naivedyam. So the naivedyam that is for the Deva. So ayam, yam, idam, the linga depends on the Visesham, whatever we are using as the Visesham. The Uttara Padasya, so Arthaha, Artha, Artham, the Uttara Pada will depend on the linga of the Visesham. So Devarthaha is the Viseshanam for Dhupaha. Devartha Viseshanam for Puja. Devartham Viseshanam for Naivedyam. Avagatam? Sarvebhya avagatam va? Mavadi. So let's do one more. So this is the linga. Now let's do vachana. So naivedyam napumsakalingam padam devartham naivedyam. If there are two naivedyas, what will be? देवार्थे नैवेद्ये देवार्थे नैवेद्ये. बहुवचने देवार्थानि नैवेद्यानि. Devarthani naivedyani. So the Deva is not changing. Deva is remaining Deva. Only the Uttarapadam, Artham, Arthe, Arthani, its Vachana depends on the Vachana and the Linga of the Uttarapadam. So Devaya idam pushpam, Devaya इमे पुष्पे देवाय इमानि पुष्पाणि. सो देवार्थं पुष्पं देवार्थे पुष्पे देवार्थानि पुष्पाणि. अवगतम्? प्रश्नाः सन्ति वा अत्र? अस्तु, अभ्यासं कुर्मः. हर्ष महोदय, भवती प्रयत्नं करोतु. ओके. वृष्ट्यर्थः जपः. सो वृष्टि इस् स्त्रीलिङ्गम्. पूर्वपदं वृष्टि अस्ति. तस्य किं कर्तव्यं? वृष्टि, सो चतुर्थी विभक्ति. चतुर्थी विभक्ति लिखितव्यं. सो चतुर्थी विभक्ति वृष्टेः, वृष्टे, वृष्टेः, वृष्ट्यै, वृष्टै. Japa is a pullingam, so it's ayam. Ayam. वृष्ट्यै अयं जपः. अर्थः कः? For the vrushti, jap karaniyam. The japa that is done for the rain. Varuna japa. Varuna japa, satyam. रोहिणी महोदय. दम्भार्थं यज्ञं. दम्भ पूर्वपदं दम्भ अस्ति. तस्य चतुर्थी विभक्तिरूपं किम् अस्ति? दम्भ
Dambhai. Dambha, it's like Rama. Oh, Damba. Okay. The Dambaya. Dambhaya. Then we have to Dambaya. fix ayam, yam, or idam. What is yajna? Yajna. What is the lingam for yajna? Napumsakalinga. No, no, yajnaha. Pullingam. Yajna. Okay. Ah, So Pullinga. ah. Pullinga. So So Dambhaya, Dambaya. uh, Dambaya ayam. ayam. Here it is yajnam. So when does yajnaha become yajnam? When does Ramaha become Ramam? um, Dambaya yajnaha tam Uttamam. Dambhaya ayam ayam ayam. उत्तमम् भगवद्गीतायां एषः श्लोकः अस्ति अनन्तरं पश्यन्तु दम्भाय अयम् and then this because this is in द्वितीया विभक्ति एकवचनं we add the tam. What is Damba, Mahadev? Dambha means showing off. So Oh, Damba, right. अत्र Dambena lopena. दम्भेन लोभेन भिया हिया Yeah. प्रिया सत्यं सो अस्मिन् श्लोके अस्ति यदि कोऽपि व्यक्तिः दम्भेन यज्ञं करोति नो चेत् स्वार्थाय किमपि कार्यं करोति यदि तत् कार्यं भगवते भगवताय भगवते अस्ति for Krishna, then that is still considered as a offering to Krishna. Ityartha shloke. दम्भा यज्ञं राजसयज्ञं राजसयज्ञं सत्यं रामु महोदय भवान् करोतु न श्रूयते रामु महोदय अस्तु मधुमती महोदय भवती करोतु संस्कृतार्था सेवा तो संस्कृत पूर्वपदं किम् अत्र संस्कृत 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 चतुर्थी रूपं किम् संस्कृत स्त्रीलिंगम सो संस्कृत संस्कृत संस्कृतं नपुंसकलिङ्गम् संस्कृत अर्थ संस्कृत संस्कृत संस्कृताय संस्कृताय सेवा अस्ति सो व्हाट विल बी द सेकंड पद इयम् इयम् उत्तमम् संस्कृताय इयं सेवा द सेवा दैट इज डन फॉर संस्कृतम प्रशांत महोदय महोदय देशार्थ प्रार्थना देशम it would be then देशाय देशाय इयम् इयम् उत्तमम् देशाय इयं प्रार्थना अर्थः कः प्रार्थना देशाय अस्ति that प्रार्थना which is done for the desha उत्तमम् देश इदानीं विग्रहवाक्यं कर्तव्यम् राजश्री विग्रह
भगवते न समस्तपदं वक्तव्यम् क्षम्यतां क्षम्यतां समस्तपदम् भगवते इमानि इमानि कर्माणि भगवतार्थानि भगवतर्थानि कर्माणि भगवतार्थानि उत्तमम् रोहिणी महोदय तस्मै इदं फलं तस्मै what is the प्रातिपदिकम् तद् तद् so idam phalam napumsakam asti so what तदर्थं tadartham phalam tamam tadartham phalam Harsha Mahoday मह्यम इदम फलम so मह्यम so अस्मत् शब्द so अस्मत् Mahyam is what vachana मह्यम is एक वचनम so kim so kartavya मत फलम मत फलम मदार्थे संपूर्णम मदार्थे फलम मदार्थे किमर्थम अत्र तदार्थे नास्ति राइट मदर्थम फलम मदर्थम फलम so mahyam is chaturthi vibhakti ekavachana of asmat shabda so we saw that whenever asmat shabda or yushmat shabda are seen in the purva pada in ekavachanam अस्मत् शब्दस्य मत् भवति युष्मत् शब्दस्य त्वत् भवति so मत् and then this is napumsakalinga so artham mat artham madartham मधुमती महोदय अश्वाय अयम् अश्वार्थः घासः grass for the horse अन्तिमः नियमः अस्ति मधुमती महोदय भवती एव पठतु झटिति चतुर्थी तत्पुरुषसमासः अर्थादीन् पञ्चशब्दान् विहाय चतुर्थ्यन्तम् अन्येन केनापि पदेन न समस्यते so the doubt that I asked so but for those 5 words चतुर्थ्यन्तम् अन्येन केनापि पदेन न समस्यते doesn't appear in other but for the 5 words गुरु दक्षिणा गुरवे दक्षिणा इति विग्रहम् अशुद्धम् so because dakshina is not one of those 5 words उत्तमम् so so गुरु दक्षिणा गुरोः दक्षिणा इत्येव विग्रहः अवगतम् अस्तु सुलभमेव इत्यहं मन्ये so with this we finish samanya tatpurusha so tatpurusha samanya tatpurusha is easy many rules to remember so we will start with something else after a break for 2 weeks or 3 weeks so Kritika Mahodaya will teach niche pratyaya in the next 2 classes or maybe 3 classes I think the class is on Saturdays, right? Shanivasare. Saturday with mornings. IST morning, Satyam. Yes. That is the only time she is available. So Saturday morning. So we will not have our regular Thursday class for the next 2 weeks.
maybe the third week also, depending on how that class happens. So 2 classes, maybe 3 classes for Nijantam. And the recording we will get on Thursday, on Saturday itself or Sunday. Whatever, whenever it's convenient for her to upload, one of those 2 days. But will you upload or will she upload? How will we get it? It will be there in the same place. We will have a link Okay. in the class notes. Okay. Nothing Fine. changes. Only the instructor, we have a guest instructor for 2 weeks or 3 weeks. She's a very good communicator, so please attend her classes. Her Sanskritam is really good. Sambhashana Sanskritam is really good. Sa Samskrita Bharatyam Shikshika asti. She teaches in Samskrita Bharati. So we are lucky to have her as a teacher. Astu. अन्ये प्रश्नाः सन्देहाः सन्ति वा? अस्तु, मङ्गलश्लोकैः समापयामः. तदनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु. राजश्री महोदय मङ्गलश्लोकं करोतु कृपया. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांति. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. धन्यवादः. धन्यवादः.